यो वै श्रद्धामनारभ्य यज्ञेन यजतेनास्येष्टाय श्रद्धततेऽपः प्रणयति श्रद्धा वा आपश्रद्धामेवारभ्य यज्ञेन यजत उभयेऽस्य देवमनुष्या इष्टाय श्रद्धतते तदाहुरति वा एतावर्तन्नेदन्ति दिवाचं मनो वा वैतानातिनेदन्तीति मनसा प्रणयति यं वै मनो न वैनाः प्रणयत्यस्कन्नः भवति एवं वेद यज्ञायुधानि संभरति यज्ञो वै यज्ञायुधानि यज्ञमेव तत्संभरति यदेकमेककं संभरेत् पितृदेवत्यानि स्युर्यत्सह सर्वाणि मानुषानि द्वे द्वे संभरति याज्ञानवाक्ययोरेव रूपं करोत्यथो मिथुनमेव यो वै दश यज्ञायुधानि वेदमुखतोऽस्ति यज्ञः कल्पतेऽस्भ्यश्च कपालानि च अग्निहोत्रहवने च शूर्पञ्च च संज्ञाचो लोकलञ्च मुसलञ्च त्रिषच्चोपलाचीतानि वै दश यज्ञायुधानि एवं वेदमुखतोऽस्य यज्ञः कल्पते यो वै देवेभ्यः प्रतिप्रोच्य यज्ञेन यजते जुषन्तेऽस्य देवा हव्यगं हविर्निरूप्यमानमभिमन्त्रयेताग्निं होतारमिहतगं हुवैति देवेभ्य एव प्रतिप्रोच्य यज्ञेन यजते जुषन्तेऽस्य देवा हव्यमेष वै यज्ञस्य गृहो गृहे त्वैव यज्ञेन यजते तदुदित्वा वाचं यच्छति यज्ञस्य धृत्या अथो मनसा वै प्रजापतिर्यज्ञमतनुत मनसैव तद्यज्ञं तनुते रक्षसामनन्नवचाराय यो वै यज्ञं योग आगते युनक्ति युङ्क्ते युञ्जाने कस्त्वायुनक्ति सत्त्वायुनक्त्वित्याह प्रजापतिर्वैकः प्रजापतिनैवैनं युनक्ति युङ्क्ते युञ्जानेषु प्रजापतिर्यज्ञानसृजताग्निहोत्रं चाग्निष्टोमं च पौर्णमासीं चोक्ष्यं चामावास्यान्तादिरात्रं च तानुदमिमेत यावदग्निहोत्रमासीत् तावानग्निष्टोमो यावती पौर्णमासी तावानुक्ष्यो यावत्यमावास्या तावानतिरात्रो य एवं विद्वानग्निहोत्रं जुहोति यावदग्निष्टोमेन पाप्नोति तावदुपाप्नोति एवं विद्वान् पौर्णमासे यजते यावदुक्षेणोपाप्नोति तावदुपाप्नोति एवं विद्वानमावास्यां यजते यावदधिरात्रेणोपाप्नोति तावदुपाप्नोति परमेष्ठिनो वा यज्ञोऽग्रासीत्तेन स्वपरमान् काष्ठामगच्छत्तेन प्रजापतिर्निरवासाय यत्तेन प्रजापतिः परमा काष्ठामगच्छत्तेनेन्द्रं निरवासाय यत्तेनेन्द्रः परमा काष्ठामगच्छत्तेनाग्निसोमौ निरवासाय यत्तेनाग्निसोमौ परमां काष्ठामगच्छतां य एवं विद्वान् दर्शपूर्णमासो यजते परमामेव काष्ठां गच्छति यो वै प्रजातेन यज्ञेन यजते प्रप्रजया पशुभिर्मिथुनैर्जायते द्वादशमासाः संवत्सरो द्वादशद्वन्द्वानि दर्शपूर्णमासयोस्तानि सम्पाद्यानेत्याहुर्वत्सञ्जोपावसृजत्युखान् चाधिश्रयत्यवदहन्ति दृढदौ च समाहन्त्यधिजपदेन पालानि चोपदधाति पुरोटासञ्चाधिश्रयत्याज्यम् च स्तम्भयजुश्च हरत्यभिजगृह्णाति वेदिम् च परिगृह्णाति पत्नीम् च सन्नह्यति प्रोक्षणीश्चासादयत्याज्यम् चैतानि वै द्वादशद्वन्द्वानि दर्शपूर्णमासयोस्तानि एवं सम्पाद्य यजते प्रजातेनैव यज्ञेन यजते प्रजया पशुभिर्मिथुनैर्जायते ध्रुवोऽसि ध्रुवोऽहगं सजाते च भूया समित्याह ध्रुवानेवैनां कुरुत उग्रो शुग्रोऽहगं सजाते च भूया समित्याह प्रतिवादिन एवैनां कुरुते विभोरश्च विभोरहगं सजाते च भूया समित्याह एवैनं प्रत्युत्पिपीते तमुपास्यते युनज्मित्वा ब्रह्मणा दैव्येनेत्याहैषवा अग्नेर्योगस्ते नैवैनं
संयुनक्ति यज्ञस्य वै समृद्धेन देवासु वर्गम् लोकमायन यज्ञस्य व्यर्थेनासुरान् पराभावयन यन्मे अग्ने अस्य यज्ञस्य ऋष्यादित्याः यज्ञस्यैव तत्समृद्धेन यजमानस्सु वर्गम् लोकमेत यज्ञस्य व्यर्थेन भ्रातुर्व्यान् पराभावयत्यग्निहोत्रमेताभिर्व्याहृतेभिरुपसादयेत् यज्ञमुखम् वा अग्निहोत्रम् ब्रह्मैता व्याहृतयो यज्ञमुख एव ब्रह्म कुरुते संवत्सरे व्याकतयेताभिरेवोपसादयेत् ब्रह्मणैवोभयतः संवत्सरम् परिगृह्णाति ऋषभोर्नमासो चातुर्मास्यान्यानभमानयेताभिर्व्याहृतेभिर्हवेगुष्यासादयेत् यज्ञमुखम् वै ऋषभोर्नमासो चातुर्मास्यानि ब्रह्मैता व्याहृतयो यज्ञमुख एव ब्रह्म कुरुते संवत्सरे पर्यागतयेताभिरेवासादयेत् ब्रह्मणैवोभयतः संवत्सरम् परिगृह्णाति यद्वै यज्ञस्य साम्ना क्रियते राष्ट्रम् यज्ञस्याधीर्गच्छति यदृजाविषम् यज्ञस्याधीर्गच्छत्यथ ब्राह्मणो नाशीर्केण यज्ञेन यजते सामिधेनीरनुभक्षन् नेताव्याहृतेः पुरस्ताद्दध्यात् ब्रह्मैव प्रतिपदम् कुरुते तथा ब्राह्मणः साशीर्केण यज्ञेन यजते यम् कामयेत यजमानम् भ्रातृव्यमस्य यज्ञस्याधीर्गच्छेदिति तस्यैताव्याहृतेः पुरोऽनुभाक्यायाम् दध्यात् भ्रातृव्यदेवत्या वै पुरोऽनुभाक्या भ्रातृव्यमेवास्य यज्ञस्याधीर्गच्छति यान् कामयेत यजमानान् समावत्येनान् यज्ञस्याधीर्गच्छेदिति तेषामेताव्याहृतेः पुरोऽनुभाक्यायार्धर्तयेकान् दध्याद्याज्यायै पुरस्तादेकान् याज्याया अर्धर्तयेकान् तथैनान् समावति यज्ञस्याधीर्गच्छति यथा वै पर्जन्यः सुपृष्टम् वर्षत्ते वै यज्ञो यजमानाय वर्षति स्थलयोधकम् परिगृह्णात्याशिषा यज्ञम् यजमानः परिगृह्णाति मनोऽधिप्राजापत्यम् मनसा मा भूतेनाभिषेत्याह मनो वै प्राजापत्यम् प्राजापत्यो यज्ञो मन एव यज्ञमात्मन् धत्ते वागस्यैन्द्रियपद्नक्षयनी वाचामेन्द्रियेणाभिषेत्याहैन्द्रिय वै वाग्वाचमेवैन्द्रियमात्मन् धत्ते यो वै सप्तदशम् प्रजापतिम् यज्ञमन्वायत्तम् वेद प्रतियज्ञेन तिष्ठति न यज्ञाभ्यगम् शत आश्रावयेति चतुरक्षरमस्तश्रौषयति चतुरक्षरम् यजेति द्व्यक्षरम् ये यजामह इति पञ्चाक्षरम् द्व्यक्षरोपकर्कार एष वै सप्तदशः प्रजापतिर्यज्ञमन्वायत्तो य एवम् वेद प्रतियज्ञेन तिष्ठति न यज्ञाभ्यगम् शते यो वै यज्ञस्य प्रागणम् मुदयनम् वेद प्रतिष्ठितेनारिष्टेन यज्ञेन सग्रस्थाम् गच्छत्याश्रावयास्तश्रौषड्यजये यजामहे वषट्कार एतद्वै यज्ञस्य प्रायणमेधा प्रतिष्ठैतदुदयनम् एवम् वेद प्रतिष्ठितेनारिष्टेन यज्ञेन सग्रस्थाम् गच्छति यो वै सोनुतारीदोऽहम् वेद दुहयेवैनाम् यज्ञो वै सोनुताश्रावयत्यैवैनामक्पद श्रौषडित्युपावासाग्यशेद्ये यजामह इत्युपासदत्वषट्कारेण दोग्ध्येष वै सोनृतागेदोः य एवम् वेद दुहयेवैनाम् देवा वै सत्रमासदतेषाम् दिशोदस्यन्दगेतामार्द्राम् पङ्क्तिमपश्यन्नाश्रावयेति पुरोभातमजनयन्नस्तु श्रौषडित्यभ्रगम् नमप्रावयन यजेति विद्युतमजनयन ये यजामह इति प्रावर्षयन्नभ्यस्तनयन् वषट्कारेण ततो वैतेभ्यो दिशः प्राप्यायन्ते एवम् वेद प्रास्मे दिशः प्यायन्ते प्रजापतिन्तो वेद प्रजापतिस्त्वम् वेदयम् प्रजापतिर्वेद सपन्यो भवत्येष वै छन्दस्य प्रजापतिराश्रावयास्तश्रौषट्टिजये यजामहे वषट्कालो य एवम्
वेद पुण्यो भवति वसन्तमृतूनाम् प्रीणामीत्याहर्तवो वै प्रयाजा ऋतूनेव प्रीणादिस्मै प्रीता यथा पूर्वम् कल्पन्ते स्मारतभोग एवम् वेदाग्ने सोमयोरहम् देव यज्ञया चक्षुष्मान् भूयासमित्याहाग्ने सोमाभ्याम् वै यज्ञश्चक्षुष्मान् ताभ्यामेव चक्षुरात्मन् धत्तेऽग्नेरहम् देव यज्ञयान्नादो भूयासमित्याहाग्निर्वै देवानामन्नादस्तेनैवान्नाद्यमात्मन् धत्ते तद्भिरस्य तद्धो भूयासममुन्दभेजमित्याहैतया वै लभ्या देवासुरानलभ्नुवन्तगैव भ्रातुर्यम् दभ्नात्यग्ने सोमयोरहम् देव यज्ञया वृत्रः भूयासमित्याहाग्ने सोमाभ्याम् वा इन्द्रो वृत्रमहन्ताभ्यामेव भ्रातुर्यज्ञस्पृणुदैन्द्राग्नयोरहम् देव यज्ञयेन्द्रियाव्यन्नादो भूयासमित्याहेन्द्रियाव्येवान्नादो भवतीन्द्रस्याहम् देव यज्ञयेन्द्रियावि भूयासमित्याहेन्द्रियाव्येव भवति महेन्द्रस्याहम् देव यज्ञया देवानम् महिमानम् गमेयमित्याह देवानमेव महिमानम् गच्छत्यग्ने सृष्टकृतोऽहम् देव यज्ञया युष्मानेकेन प्रतिष्ठाम् गमेयमित्याहायुरेवात्मन् धत्ते प्रतियज्ञेन तिष्ठति इन्द्रम् वो विश्वदस्परिहवामहे जनेभ्यः अस्माकमस्तु केवलः इन्द्रम् नरो नेमधिताः वन्दे यत्पार्यायुरजते धियस्ताः शूरो निषादाशवदश्च गान आगोमदिव्रजे भजात्वन्नः इन्द्रियाणि शतक्रतो याते जनेषु पञ्चसु इन्द्रतानि त आवृणे अनुतेदाय मह इन्द्रियाय सत्राते विश्वमनुवृत्रहत्ये अनुक्षत्रमनसहोगचत्रेन्द्रदेवेभिर्णुते निषह्ये आयस्मिन् सप्तवासवास्तिष्ठन्ति स्वारुहो यथा ऋषिर्हयेर्घः श्रुत्तम इन्द्रस्य घर्मो अतिथिः आवासु पक्वमैरया सूर्यगौरोहयो दिवि घर्मन्न सामन्तपतासु भक्तिभिर्जुष्टम् गिर्वणसे गिरः इन्द्रमिद्गाथिनो बृहदिन्द्रमर्केभिरर्किणः इन्द्रम् वानेरणोषत गायन्ति त्वा गायत्रिणोर्चन्त्यर्कमर्किणः ब्रह्माणस्पाशतक्रतमुद्भगम् शमिव ये विरे अगम् होमजे प्रभरे मामनेषामोषिष्ठता पुन्ने सुमतिम् गृणानाः इदमिन्द्रप्रतिहव्यम् गृभागसत्याः सन्ति यजमानस्य कामाः विवेशयन्माधिगणाजजानस्तवै पुरापार्यादिन्द्रवह्नः अगुंहसो यत्र वीपरद्यथा नो नावे भयान्तमुभये हवन्ते प्रसम्राजम् प्रथममद्धराणामगुंहोमुचम् वृषभम् यज्ञियानाम् अपान्नपादमश्विनाहयन्तमस्मिन्नर इन्द्रियम् धत्तमोजः विनयेन्द्रमधो देहिनीचायच्छपृतन्यतः अधस्पदन्तमेधियो अस्माकम् अभिदासति इन्द्रक्षत्रमभिवाममोजो जायथा वृषभजर्षणीनाम् अपालतो जनममित्रयन्तमुरुम् देवेभ्यो अवृणोरुलोकम् मृगो न भीमः कुजलादिरेष्ठाः परावराजगामापरस्याः श्रीगम् सगुंशायपमिन्द्रजग्मम् विशत्रोऽनुदस्व विशत्रोऽनुदविवृद्धस्य हनोरुज विमन्यमिन्द्रभामितो मित्रस्याभिलाषतः रातारमिन्द्रमवितारमिन्द्रगम् हवे हवे सुखमगुम् शूरमिन्द्रम् हुवे शक्रम् पुरोहोदमिन्द्रज्ञः स्वस्ति नो मघवा भात्मिन्द्रः माते अस्यागुम् सहसा वन्परिष्टा वघाय भूमहरिवः परादै प्रायस्वनो वृकेभिर्वरोधैस्तव प्रियासः सूरिषः स्याम अनवस्ते रथमश्वायदक्षन् पष्टा वज्रम् पुरोहोदद्युमन्तम् ब्रह्माण इन्द्रम् महयन्तो अर्कैरवर्धयन्नः गेहन्तवावो कृष्णे यत्ते वृणो अर्कमर्चानिन्द्रग्रावाणो अदितिः सजोषाः अनश्वासो ये पवयो रथा इन्द्रेषिताभ्यवर्तन् ददस्योन् ॐ पाक
यज्ञम् वा अन्वाहिताग्नेः पशव उपतिष्ठन् दगिटा खलु वैपाकयज्ञस्यैषान्तरा प्रयाजानो याजानि यजमानस्य लोके बहिदातावा क्रियमाणामभिमन्त्रयेत स्वरूपवर्षवर्णये पशवो वा इडावशो नेवोपक्वयते यज्ञम् वै देवा अदुत्रणयज्ञो सुरागम् मधुहत्ते सुरायज्ञदुग्धाः परा भवति यो वै यज्ञस्य दोहम् विद्वान् यजतेऽप्यन्यम् यजमानम् दुहे सा मे सत्याशीरस्य यज्ञस्य भूयादित्याहैष वै यज्ञस्य दोहस्तेनैवैनम् दुहे प्रत्ता वै गौर्दुहे प्रत्येषा यजमानाय दुहये देवा इडाये स्तनायुगोपभूतेति वायुर्वत्सो यदि होतेनामुपक्वयेत तर्हि यजमानो होतारवीक्षमानो वायुम् मनसाध्यायेन्मात्रे वत्समुपावसृजति सर्वेण वै यज्ञेन देवाः सुवर्गम् लोकमायन्वागयज्ञेन मनुरश्नाम् यत्सेडामनमुपावर्तदताम् देवासुराभ्यह्वयन्त प्रतीचीन् देवाः पराजीमधुराः सा देवानुपावर्तत पशवो वै तद्देवानवृणत पशवो सुरानजहुर्यम् कामयेता पशुस्यादिति पराजेन्द्रस्येडामुपह्वयेता पशुरेव भवति यम् कामयेत पशुमान् स्यादिति प्रतीचीन्द्रस्येडामुपह्वयेत पशुमानेव भवति ब्रह्मवादिनो वदन्ति सत्त्वायिनामुपह्वयेतीरामभूयात्मानमिडायामुपह्वयेते दिशानः प्रिया सुप्रदोर्तिर्मघोनेत्याहेणामेवोपभूयात्मानमिडायामुपह्वयते व्यस्तमिव वा एतज्जैज्ञस्य यदिदासामि प्राश्नन्ति सामिमार्जयन्त एतत्प्रतिवासुराणाम् यज्ञो व्यच्छय्य ब्रह्मणा देवाः समलधुर्बृहस्पतिस्तनुतामिमन्नयित्याह ब्रह्म वै देवानाम् बृहस्पतिर्ब्रह्मणैव यज्ञकम् सन्दधाति विच्छिन्नै यज्ञकम् समिमम् दधात्वित्याह सन्तत्यै विश्वे देवा इहमादयन्तामित्याह सन्तत्यैव यज्ञम् देवेभ्यो न दिशति याम् वै यज्ञे दक्षिणाम् ददाजितामस्य पशवो न सङ्क्रामन्ति स केशयी जानो पशुर्भावुको यजमानेन खलु वै तत्कार्यमित्याहुर्यथा देवत्रा दत्तम् कुर्वेतात्मन् पशून् भ्रमयेते दिव्रध्रपिन्भस्मेत्याह यज्ञो वै ब्रध्नो यज्ञमेव तन्मह यत्यथो देवत्रैव दत्तम् कुरुत आत्मन् पशून् भ्रमयते ददतो मे माक्षायेत्याहाक्षितिमेवोपैति कुर्वतो मे मोपदसदित्याह भूमानमेवोपैति सर्गश्रवाहसौ वर्तनसस्तुमिम् जमोपोजितिमुवाजयत्सत्रिणागम् होत भोः कामिडामुपाक्वसा इति तामुपाक्वैति होवाजया प्राणेन देवान् दाधारव्यानेन मनुष्यानपानेन पितॄनिति छिनत्ति सा न छिनत्ति इति छिनत्तीति होवाच शरीरम् वा अस्यैतदुपाक्वसा इति होवाच गौर्वा अस्यै शरीरङ्गम् भावतो तत्पर्यवदताम् या यज्ञे दीयते सा प्राणेन देवान् दाधारयया मनुष्या जीवन्ति सा व्यानेन मनुष्यानेयाम् पितृभ्यो घ्नन्ति सा पानेन पितॄन् एवम् वेद पशुमान् भवत्यथ वैदामुपाक्वैति होवाच प्रजाः प्रभवन्ते प्रत्याभवतेत्यन्नम् वा अस्यैतदुपाक्वसा इति होवाचौषधयो वा अस्यान्नमोषधयो वै प्रजाः प्रभवन्ते प्रत्याभवन्ति य एवम् वेदान्नादो भवत्यथ वैदामुपाक्वैति होवाचया प्रजाः परा भवन्तिरनुगृह्णाति प्रत्याभवन्तेर्गृह्णातीति प्रतिष्ठाम् वा अस्यैतदुपाक्वसा इति होवाचेयम् वा अस्यै प्रतिष्ठेयम् वै प्रजाः परा भवन्तिरनुगृह्णाति प्रत्याभवन्तेर्गृह्णाति य एवम् वेद प्रत्येपतिष्ठकृशवैतामुपाक्वैति होवाच यस्यै निक्रमणे घृतम् प्रजाः सञ्जीवन्ते पिबन्तीति छिनत्ति सा न छिनत्ति
इति रचिनत्तीति होवाच प्रतिजनयति तेषवायिडामुपाप्रसा इति होवाच वृष्टिर्वायिडा वृष्णेवैनिक्रमणे श्रुतम् प्रजाः सञ्जीवन्ति पिबन्ति य एवम् वेद प्रैव जायते नादो भवति परोक्षम् वा अन्ये देवा युज्यन्ते प्रत्यक्षमन्ये यद्यजते य एव देवाः परोक्षमिज्यन्ते तानेव तद्यजति यदन्वाहार्यमाहरत्येते वै देवाः प्रत्यक्षम् यद्ब्राह्मणास्तानेव तेन प्रेणात् यथो दक्षिणैवास्यैषाथो यज्ञस्यैव छिद्रमपि दधाति यद्वै यज्ञस्य क्रूरम् यद्विरिष्टम् तदन्वाहार्येणान् वाहरति तदन्वाहार्यस्यान्वाहार्यत्वम् देवदूता वा एते यदृत्विजो यदन्वाहार्यमाहरति देवदूतानेव प्रीणाति प्रजापतिर्देवेभ्य यज्ञान् यादि सत्सरिति चानो मन्यत स एतमन्वाहार्यमभक्तमपश्यत्तमात्मन्न सत्तस वागेश प्राजापत्यो यदन्वाहार्यो यस्यैवम् विदुषोऽन्वाहार्या क्रियते साक्षादेव प्रजापतिमर्ध्नात्यपरिमितो मृत्योपरिमितः प्रजापतिः प्रजापतेराप्यै देवा वै यद्यज्ञे कुर्वत तदसुरा कुर्वत ते देवा एतम् प्राजापत्यमन्वाहार्यमपश्यन्तमन्वाहरम् तदतो देवा अभवन् परासुरा यस्यैवम् विदुषोऽन्वाहार्यः क्रियते भवत्यात्मना परास्य भ्रातुर्यो भवति यज्ञेन वा निष्टीभक्त्वेन पूर्ति यस्यैवम् विदुषोऽन्वाहार्या क्रियते सत्त्वे वेष्टा पूर्ति प्रजापतेर्भागोऽसीत्याह प्रजापतिमेव भागधेयेन समर्थयत्यूर्जस्वान् पयस्वानित्याहोर्जमेवास्मिन् पयो दधाति प्राणापानौ मे पाहि समानव्यानौ मे पाहीत्याहाशिषमेवैतामाशास्तेक्षितोऽस्य क्षित्यै त्वा वामे श्रेष्ठामुत्रामस्मन् लोक इत्याह क्षीयते वामुष्मन् लोकेन्न मितः प्रदानज्ञह्यमुष्मन् लोके प्रजामुपजीवन्ति यदेवमभिवृषत्यक्षितिमेवैमद्गमयति नास्यामुष्मन् लोकेन्न क्षीयते बर्हिषोऽहम् देवयज्ञया प्रजावान् भूयासमित्याह बर्हिषा वै प्रजापतिः प्रजा असृजत तेनैव प्रजा सृजते न राशकंसस्याहम् देवयज्ञया पशुमान् भूयासमित्याह न राशकंसेन वै प्रजापतिः पशून् सृजत तेनैव पशून् सृजतेऽग्ने स्पृष्टकृतोऽहम् देवयज्ञया युष्मान् यज्ञेन प्रतिष्ठाङ्गमेयमित्याहाय देवात्मन् धत्ते प्रतियज्ञेन तिष्ठति दर्शपूर्णमासयोर्वै देवा उज्जति मनोदजयन्दर्शपूर्णमासाभ्यामसुरानपानुदन्ताग्नेरहमुज्जति मनोज्येषमित्याह दर्शपूर्णमासयोरेव देवतानाम् यजमानमुज्जति मनोज्जयति दर्शपूर्णमासाभ्याम् भ्रातुर्व्यानपनुदते वाचवदेभ्याम् व्यूहत्यन्नम् वै वाचोन्नमेवावरुन्धे द्वाभ्याम् प्रतिष्ठत्ते यो वै यज्ञस्य द्वौदोः विद्वान् एतदुभयत एव यज्ञम् तु हे पुरस्ताच्चोपरिष्टाच्चैषवा अन्यो यज्ञस्य दोहगिडायामन्यो यर्हि होता यजमानस्य नाम गृह्णीयात् तर्हि ब्रूयादेमा अग्मन्नाशिषो दोहकामा इति सग्रस्तुता एव देवता दुहेथो उभयत एव यज्ञम् दुहे पुरस्ताच्चोपरिष्टाच्च रोहितेन त्वाग्निर्देवताङ्गमयत्वित्याहैते वै देवाश्वा यजमानः प्रस्तरो यदेतैः प्रस्तरम् प्रहरति देवाश्वैरेव यजमानकम् सुवर्गम् लोकम् गमयति विते मुञ्जामिरशनाभिरश्मीनित्याहैषवाग्नेर्विमोकस्तेनैवैनम् विमुञ्जति विष्णोः संयोरहम् देव यज्ञया यज्ञेन प्रतिष्ठाङ्गमेयमित्याह यज्ञो वै विष्णुर्यज्ञगेवान्तरः प्रतिष्ठति सोमस्याहम् देव यज्ञया सुरेतारेतोऽधिषीयेत्याह सोमो वै रेतोधास्तेनैव रेत आत्मन् धत्ते त्वष्टुरहम् देव यज्ञया पशूनागम् रूपम् पुषेयमित्याह त्वष्टा वै पशूनाम्
मिथुनानागम् रूपकृत्येनैव पशूनागम् रूपमात्रम् धत्ते देवानाम् पत्नीरग्निर्गृहपतिर्यज्ञस्य मिथुनम् त्रयोरहम् देवयज्ञया मिथुनेन प्रभूया समित्याहैतस्माद्वै मिथुनात् प्रजापतिर्मिथुनेन प्राजायत तस्मादेव यजमानो मिथुनेन प्रजायते वेदोऽधिमित्यरसि विधेयेत्याह वेदेन वै देवा असुराणाम् वित्तम् वेद्यमविन्दम् तद्वेदस्य वेदत्वं यद्यध्यातुर्व्यस्याभिध्याये तस्य नाम गृह्णीयात् तदेवास्य सर्वम् वृङ्क्ते भृतवन्तम् कुलागिनकम् राजस्पोषकम् सहस्रिणम् वेदो ददातुभाजिनमित्याह प्रसहस्रम् पशूनाप्नोत्यास्य प्रजायाम् भाजी जायते एवम् वेद ध्रुवाम् वैरिच्यमानाय यज्ञो निरुच्यते यज्ञम् यजमानो यजमानम् प्रजा ध्रुवामाप्यायमानाय यज्ञोन्वाप्यायते यज्ञम् यजमानो यजमानम् प्रजा आप्यायताम् ध्रुवा धृतेनेत्याह ध्रुवामेवाप्याययति कामाप्यायमानाय यज्ञोन्वाप्यायते यज्ञम् यजमानो यजमानम् प्रजा प्रजापतेर्विभान्नाम लोकस्य तस्मैज्ञस्त्वादधामि सह यजमानेनेत्याहायम् वै प्रजापतेर्विभान्नाम लोकस्तस्मिन्नेवैनम् दधाति सह यजमानेन रिच्यत इव वागेतद्यज्यजते यद्यजमानभागम् प्राश्नात्यात्मानमेव प्रीणात्येतावान् वै यज्ञो यावान् यजमानभागो यज्ञो यजमानो यद्यजमानभागम् प्राश्नाति यज्ञ एव यज्ञम् प्रतिष्ठापयत्येतद्वै सूयवसकम् सोदकम् यद्बर्हिश्चापश्चैतद्यजमानस्यायतनम् यद्वेदर्यत्पूर्णपात्रमन्तर्वेदि निनयति स्वयेवायतने सूयवसकम् सोदकम् कुरुते सरसि सन्मे भूया इत्याहापो वै यज्ञ आपोमृतम् यज्ञमेवामृतमात्मम् धत्ते सर्वाणि वै भूतानि व्रतमुपयन्तमनोपयन्ति प्राच्याम् दिशि देवाहित्युजो मार्जयन्तामित्याहैषवैतरिषपूर्णमासयोरवभृथो यान्येवैनम् भूतानि व्रतमुपयन्तमनोपयन्ति तैरेव सहावभृथमवैदि विष्णुमुखा वै देवाश्छन्दोभिरिमान् लोकानपजेयमभ्यजयन यद्विष्णुक्रमान् क्रमदे विष्णुरेव भूत्वा यजमानश्छन्दोभिरिमान् लोकानपजेयमभिजयति विष्णाक्रमास्यभिमादिहेत्याह गायत्री वै पृथिवी त्रैष्टभमन्तरिक्षम् जागते द्योरानुष्टभेर्तिछन्दोभिरेवेमान् लोकानि यथा पूर्वमभिजयति अगन्वसुभः सुवर्गन्वेत्याह सुवर्गमेव लोकमेति सन्दृशस्ते माचित्सियत्ते तपस्तस्मै देवा वृक्षेत्याह यथा यजुरेवैतत्सुभोरश्रेष्ठो रश्मी नामायुर्धास्यायुर्मेधेहीत्याहाशिषमेवैतामाशास्ते प्रवागेशोऽस्मान् लोकाच्यवदेयो विष्णुक्रमान् क्रमते सुवर्गाय हि लोकाय विष्णुक्रमाः क्रम्यन्ते ब्रह्मवादिनो वदन्ति सत्त्वे विष्णुक्रमान् क्रमेते इमान् लोकान् भ्रातृव्यस्य संविद्य पुनरिमम् लोकम् प्रत्यवरो हेदित्येष वा अस्य लोकस्य प्रत्यवरोः यदा हेदमहममम् भ्रातृव्यमाभ्यो विभ्योऽस्यैति वैतीमानेव लोकान् भ्रातृव्यस्य संविद्य पुनरिमम् लोकम् प्रत्यवरोहति सञ्ज्योतिषा भूममित्याहास्मिन्नेव लोके प्रतिष्ठत्यैन्द्रियमावृतमन्वावर्तयित्याहासौ वा आदित्यैन्द्रस्तस्यैवावृतमनुपर्यावर्तते दक्षिणापर्यावर्तते स्वमेव वीर्यमनुपर्यावर्तते तस्मात् दक्षिणोऽर्ध आत्मनो वीर्यावत्परोऽसो आदित्यस्यैवावृतमनुपर्यावर्तते समहम् प्रजया सम्मया प्रजेत्याहाशिषमेवैतामाशास्ते समिद्धो अग्ने मेदीदिहितमे धाते अग्ने दीद्या समित्याह यथा यजुरेवैतद्वसुमान् यज्ञो वसीयान् भूया समित्याहाशिषमेवैतामाशास्ते बहुवैकारिकपत्यस्यान्ते मिश्रमिव चर्यत आग्निपावमानेभ्यो
गार्हवत्यमुपतिष्ठते पुनात्रेवाग्निम् पुनीत आत्मानम् द्वाभ्याम् प्रतिष्ठित्य अग्ने गृहपद इत्याह यथा यजुरेवैतच्छतकम् हिमालित्याह शतन्ता हेमन्तानन्धिजीये दिवा वैतदाकपुत्रस्य नाम गृह्णात्यन्नादमेवैनम् करोजिनामाशिषमाशासेदन्तमे ज्योतिष्पदेविब्रोजाद्यस्य पुत्रो जातस्यात्तेजस्वेवास्य ब्रह्मवर्चसी पुत्रो जायतेतामाशिषमाशासेमस्मै ज्योतिष्पदेविब्रोजाद्यस्य पुत्रो जातस्यात्तेज एवास्मिन् ब्रह्मवर्चसन् दधाति यो वै यज्ञम् प्रयुज्यन विमुञ्जत्य प्रतिष्ठानो वै सभवतिकस्त्वायुनक्तिसत्त्वा विमुञ्जत्वित्याह प्रजापतिर्वेगः प्रजापतिनैवैन युनक्ति प्रजापतिना विमुञ्चति प्रतिष्ठित्या ईश्वरम् वै व्रतमविसृष्टम् प्रतहोऽग्नेः व्रतपदे व्रतमचारिषमित्याह व्रतमेव विसृजते शान्त्या अप्रदाहाय पराङ्गवावयज्ञये दिननिवर्तते पुनर्यो वै यज्ञस्य पुनरारम्भम् विद्वान् यजतेतमभिनिवर्तते यज्ञो बभूव सा बभूवेत्याहैष वै यज्ञस्य पुनरारम्भस्तेनैवैनम् पुनरानभतेन वरुद्धा वा एतस्य विराट्याहितार्यः सन्नसभः पशवः खलु वै ब्राह्मणस्य सभेष्ट्वा प्रामुक्रम्य ब्रूयात् गोमागम् अग्नेऽभिमागम् अश्वी यज्ञयत्यवदभागम् रुन्धे प्रसहस्रम् पशूनाप्नोत्यास्य प्रजायाम् वाजी जायते देवसविदः प्रसुभयज्ञम् प्रसुभयज्ञपतिम् भगाय दिव्यो गन्धर्वः केतपोऽकेतन्नः पुनातु वाचस्पतिर्वाचमद्यस्वदादिनः इन्द्रस्य वज्रो शिवात्रभ्यस्तजायम् वृत्रम् वध्यात् वाचस्य न प्रसवे मातरम् महीमतिजन्नाम वचसा करामहे यस्यामिदम् विश्वम् भुवनमा विवेशतस्याम् नो देवः सविता धर्मसा विशत् अप्सन्तरमृतमप्सुभेषजमपामुदप्रशस्तिष्पश्वा भवसवाजिनः वायुर्वा त्वा मनुर्वा त्वा गन्धर्वाः सप्तविंशतिः ते अग्रे अश्वमायुञ्जन्ते अस्मिन् जवमादधुः अपरान्नपादासु हेमनिगपूर्भिः ककुद्भान् प्रतोर्चर्वाजसातमस्तेनायम् वाचकम् सेत् विष्णाक्रमादिविष्णाक्रान्तमसिविष्णार्विक्रान्तमस्यङ्कौर्निङ्गामभितो रथञ्यौद्भान्तम् वातार्कमनुसञ्चरन्तो दूरेः गिरिन्द्रियाभान् परत्रीशेनोऽग्नयः पप्रयः पारयन्तो देवस्याहकम् सविदुः प्रसवे बृहस्पतिना वाजिता वाजम् ज्येषम् देवस्याहकम् सविदुः प्रसवे बृहस्पतिना वाजिता वरिष्ठन्नाककुम् गृहेयमिन्द्राय वाचम् वदतेन्द्रम् वाचम् जापयतेन्द्रो वाचमजयिते अश्वाजनि वाजिनि वाजेषु वाजिने भत्युष्वान् समत्सु वाजय अर्वासि सप्तरसि वाज्यशिवाजिनो वाजम् धावतमरुताम् प्रसवे जयदवियोजनामिमेध्वमध्वनः कभ्रेतकाष्ठाम् गच्छत वाजे वाजेवत वाजिनो नोधरेषु विप्रा अमृतारजज्ञाः अस्य मध्वः पिबतमादगद्धम् तृप्तायातपतिभिर्देवयानैः तेनो अर्वन्तो हवनः श्रुतो हवम् विश्वे शृण्वन्तु वाजिनः विदर्द्रवः सहस्रथा मेधसा तादृश्यवः महोरेरत्रयुम् समिषेषु जभृजे सन्नो भवन्तु वाजिनो हवेषु देवतातामिदर्द्रवः स्वर्गाः जम्भयन्तो हिमृगकुम् रक्षाकुम् सिसनेऽस्मद्विगवर्णमीवाः एषस्य वाजे क्षिपणिम् तुरण्यतिग्रीवायाम् बद्धो अपि कक्ष आसनि ृन्दधिग्रामसन्तवे तत्प्रथामङ्गागस्त्यन् वापणी फणत् तस्मास्य द्रवदस्वरम् निडः पर्णन्नवेरणुवादिप्रगर्भिणः शेनस्य वध्वजतो अङ्गसम्परितधिग्राविण्णः सहोर्जातरित्रतः आमावाजस्य प्रसवो जगम्यादाद्या वा पृथिवी विश्वशम्भू आमागन्ताम् पितरा मातरा च मा सोमो अमुदत्वाय गम्यात्
वाजिनो वाजजितो वाजगुं सरिष्यन्तो वाजम् जेष्यन्तो बृहस्पतेर्भागमवजिघ्रत वाजिनो वाजजितो वाजगुं सदृभागुं स्ववाजम् जिगिवागुं स्वबृहस्पतेर्भागे निवर्ध्वमियम् वस्सा सत्या सन्धा भूद्यामिन्द्रेण समसध्वमजीजिपदवनस्पते इन्द्रम् वाजम् विमुच्यध्वम् क्षत्रस्योल्पमधि क्षत्रस्य योनिरधिजायये हि सुगोरोहा वरोहा वहिसुवरहम् न उभयोः सुगोरोक्ष्यामि वाजश्च प्रसवश्चाभिजश्च क्रतुश्च सुवश्च मूर्धाय व्यष्टियश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् श्रोत्रम् यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग्यज्ञेन कल्पतामात्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पतागुम् सुवर्देवागुम् अगन्मामृता अभूम प्रजापते प्रजा अभूमसमहम् प्रजया सम्मया प्रजा समहगुम् राजस्पोषेण सम्मया राजस्पोषोन्नायत्वान्नाद्यायत्वा वाजायत्वा वाजजित्याये त्वामृतमसि पुष्टिरसि प्रजननमसि वाजस्येवम् प्रसवः सुषुवे अग्रे सोमगुम् राजानमोषयेष्वप्सु तास्मभ्यम् मधुमतेर्भवन्तु वयगुम् राष्ट्रे जाग्र्यामपुरोहिताः वाजस्येदम् प्रथम आपभूवे माच विश्वा भुवनानि सर्वतः सविराजम् पर्येति प्रजानम् प्रजाम् पुष्टिम् वर्धयमानो अस्मे वाजस्येमाम् प्रथमशिश्रिगेतिरमिमाच विश्वा भुवनानि सम्राट् अयित्सन्दन्दापयत प्रजानम् त्रयम् च नः सर्ववीरान्नियच्छतु अग्ने अच्छावदेहनः प्रतिनः सुमना भव प्रणो यच्छ भुवस्पते धनदा असिनस्त्वम् प्रणो यच्छत्वर्यमा प्रभगः प्रबृहस्पतिः प्रदेवाः प्रोतसोनुता प्रवाग्देवी ददातु नः हरिगमनम् बृहस्पतिमिन्द्रम् दानाय चोदय वारम् विष्णुकुम् सरस्वतीकुम् सवितारम् च वाजिनम् सोमकुम् राजानम् वरुणमग्निमन्वारभामहे आदित्यान् विष्णुकुम् सौर्यम् ब्रह्माणम् च बृहस्पतिम् देवस्य त्वादविदः प्रथमेऽश्विनार्बाहुभ्याम् ओष्णाहस्ताभ्यागम् सरस्वत्यै वाचो यन्तुर्यन्त्रेणाग्ने स्वासाम्राज्येनाभिषिञ्चामीन्द्रस्य बृहस्पते स्वासाम्राज्येनाभिषिञ्चामि अर्गेकाक्षरेण वाचमुदयेदश्विनोऽभ्यक्षरेण प्राणापानामुदयताम् विष्णुस्त्यक्षरेण त्रीन् लोकानुदयत् सोमश्चतुरक्षरेण चतुष्पदपशोमुदयत्पूषा पञ्चाक्षरेण पङ्क्तिमुदयत् धाता षडक्षरेण षडतोनुदयन् मरुदः सप्ताक्षरेण सप्तपदाकुम् षट्पदीमुदयन् बृहस्पतिरष्टाक्षरेण गायत्रीमुदयन् मित्रो नवाक्षरेण देवताग्रस्त्वामुदयन् वरुणो दशाक्षरेण विराजमुदयदिन्द्रेकादशाक्षरेण चष्टभमुदयद्विश्वे देवा द्वादशाक्षरेण जगतीमुदयन् बसवस्त्रयोदशाक्षरेण त्रयोदशग्रस्त्वामुदयन् रुद्राश्चतुर्दशाक्षरेण चतुर्दशग्रस्त्वामुदयन्नादित्याः पञ्चदशाक्षरेण पञ्चदशग्रस्त्वामुदयन् षोडशाक्षरेण षोडशग्रस्त्वामुदयत् प्रजापतिः सप्तदशाक्षरेण सप्तदशग्रस्त्वामुदयत् उपयामगृहीतोऽसि निषदन्तादृषदम् भुवनसुतमिन्द्राय दुष्टम् गृह्णान् मेषतेयो निरिन्द्राय त्वोपयामगृहीतोऽस्यक्षुषदम् त्वाघृतसदम् व्योमसुतमिन्द्राय दुष्टम् गृह्णान् मेषतेयो निरिन्द्राय त्वोपयामगृहीतोऽसि पृथिविषदम् त्वान्तरिक्षसदम् नागसुतमिन्द्राय दुष्टम् गृह्णान् मेषतेयो निरिन्द्राय त्वा ये ग्रहाः पञ्चजनीनागेषाम् तिस्रः परमजाः तेभ्यः कोशः समुज्जितः तेषाम् विषुप्रयाणामिषमोर्जगुम् समग्रभीमेषतेयो निरिन्द्राय त्वा
अपागम् रथमुद्वयतकम् सूर्यरश्मिकम् समाभृतम् अपागम् रथस्य यो रथस्तम्बो गण्धाम्यत्तममेष तेजो यदिन्द्रायत्वा अयाविष्ठा जनयम् गर्वराणि सहिभिर्भूर्वाय गातुः सप्रत्युदयेद्धरणो मध्वो अग्रग्यस्वायाङ्ग्यत्तनुवाम् तनोमैरयदा उपयागृहीतोऽसि प्रजापतये त्वाजुष्टम् गृह्णाम्येष तेजोनिः प्रजापतये त्वा